ज्ञानां नमो भगवते पुरुषाय तुभ्यं वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् विस्मयात् परं किमपि तत्त्वमहं न जाने। क्लास कर रहे हैं, ऑनलाइन क्लास है। इदानीं अत्र अस्माकम् आचार्याः परमसम्माननीयाः केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य साहित्य विभागाध्यक्षाः प्रोफेसर रामकुमार शर्मा महाभागाः अत्र अस्मान् उद्बोधयितुं समागताः सन्ति। अतः तेषाम् अस्मिन् कार्यक्रमे अहं हार्दान् स्वागतान् व्याहरामि। किञ्च एते आचार्याः अस्यैव अस्माकं विश्वविद्यालयस्य प्राक्तनाः छात्राः आसन् इति अस्माकं कृते गौरवाय कल्पते। आचार्याणां न केवलं साहित्यशास्त्रे अपितु इतरेषु शास्त्रेष्वपि अनितरसाधारणगतिः अस्ति इति अस्माकं सर्वेषामपि सम्प्रत्ययः। अस्माकं परमं सौभाग्यं यत् तादृशाः आचार्याः अत्र अस्माकं प्रार्थनाम् अङ्गीकृत्य अत्र उपस्थिताः सन्ति, अस्माकं मार्गदर्शनं कर्तुम् अत्र विराजमानाः सन्ति। अतः तेषाम् आचार्याणां चरणनलिनयोः मदीयाः साष्टाङ्गाः प्रणामाः विलसन्तु। किञ्च आचार्यान् अधुना अहं प्रार्थये यत्ते स्वीयां कक्षाम् इदानीम् आरब्धुं पारयन्ति परम सम्माननीयाः आचार्याः रामकुमार शर्मा महाभागाः। गुरुजी आप म्यूट हैं, अनम्यूट कर लेंगे एक बार। हाँ गुरुजी अभी अनम्यूट करिए, मैंने यहाँ से हाँ ओके जी, आवाज आ रही है गुरुजी? हाँ हाँ ठीक है। यत् पाद पंकज रजः परिमार्जितेषु चेतः सुदर्पण तला मलतां गतेषु शब्दार्थ संपद उदारतराः स्फुरन्ति विघ्नच्छिदेस्तु भगवान् सगणाधिनाथः। विघ्नच्छिदेस्तु भगवान् सगणाधिनाथः। अहम कामेश्वर सिंह संस्कृत विश्वविद्यालयस्य छात्रः। अहम रामकुमार शर्मा तत्रत्यान् सर्वान् गुरुजनान्
प्रणमामि यथा योगम आशिषा अन्यान् सभाजयामि च। अद्य विश्वविद्यालयेन मह्यम अस्यां कक्षायां किमपि वक्तुम् अवसरः प्रदत्तः। एतदर्थम् अधमर्नथाम् आभारं बिभर्मि। मह्यम विषयः प्रदत्तः वर्तते अलंकार शास्त्रे अथवा काव्यशास्त्रे अनुसंधानस्य संभावना इति। तत्र काः संभावनाः भवितुम् अर्हन्ति इति दिगत्र प्रदर्श्यते। अलंकार शास्त्रीयाः अनेके ग्रंथाः सन्ति। येषाम् उपरि प्रायेण अनुसंधानानि जातानि, तथापि अलंकार शास्त्रस्य सर्वः अंशः अनुसंहितः, सर्वे अंशाः अनुसंहिताः इति निश्चप्रचं वक्तुं न शक्यते। तत्र ये अंशाः अनुसन्धेयाः सन्ति तेषाम् उपरि विचारः अत्र प्रस्तूयते। अत्र द्विधा विचारः कर्तुं शक्यते। अलंकार शास्त्रेषु शास्त्रांतर विषयाणां संभावनाः काः काः भवितुम् अर्हन्ति इति। तत्र शास्त्रांतर विषयानुसंधानस्य संभावनाः पूर्वं प्रतिपाद्यन्ते। मुख्य रूपेण अलंकार शास्त्रं व्याकरण शास्त्रेण समीपतया संबद्धं वर्तते। अलंकार शास्त्रं व्याकरण शास्त्रं च समानतंत्रम् इति वक्तुं शक्यते। व्याकरणे ये अंशाः विचारिताः ततः उपरि अपि विचारः अलंकार शास्त्रे विहितः अस्ति। यथा व्याकरण शास्त्र दृष्ट्या मृगचक्षुषमद्राक्षम् इति प्रयोगः साधु वर्तते। मृगचक्षुषं मृगनयनाम् अहम् अद्राक्षं दृष्टवान् इति अर्थम् इदं वाक्यं बोधयति। अत्र व्याकरण शास्त्र दृशा काचनापि अशुद्धिः
नास्ति। किंतु काव्यशास्त्र दृशा यदा विचारयामः तर्हि मृगचक्षुसमुद्राक्षम् इति शृंगाररसप्रयोगे श्रुतिकटुत्वेन एतत् पदम् असाधु इति रसदृष्ट्या विचार्यते। एवं अलंकारशास्त्रम व्याकरणस्य न्यूनताम् अपाकरोति। कस्मिन् प्रसंगे कीदृशस्य शब्दस्य प्रयोगः भवेदिति। अलंकारशास्त्रस्य विकासे व्याकरणशास्त्रस्य महदवदानं वर्तते। अत्र व्याकरणशास्त्रीयाः अनेके विषयाः अनुसन्धातुं शक्यन्ते। तत्र दिङ्मात्रम् उच्यते। यथा त्वा प्रत्यय विषये व्याकरणशास्त्रे अस्ति यत् तिङन्त क्रियापेक्षया एव पौर्वकाल्यं क्रियायां त्वा प्रत्ययेन बोध्यते। किंतु व्यक्ति विवेककारः यः वर्तते स व्यक्ति विवेके किमपि पृथक विचारं कृतवान्। स कथयति यदि एवं वाक्यं भवति रामः स्नात्वा भुक्त्वा पीत्वा व्रजति। अत्र व्याकरणशास्त्र दृष्ट्या तिङन्त क्रिया या वर्तते व्रजन क्रिया सा एव शाब्दबोधे मुख्य विशेष्यतया भाति। तां व्रजन क्रियाम् अपेक्ष्य एव पूर्ववर्तिनीषु स्नानादि क्रियासु पौर्वकाल्यं भवति कि रामः स्नात्वा गच्छति, रामः स्नात् पीत्वा खादित्वा गच्छति, रामः पीत्वा गच्छति अथवा व्रजति। किंतु अत्र व्यक्ति विवेककारेण विचारितं यत् अनुभवः वर्तते अत्र कि रामः पूर्वं स्नातवान्, ततः भुक्तवान्, ततः पीतवान्, ततश्च गतवान्। अत्र स्नानक्रियायां पूर्वकालता त्वा प्रत्ययेन भोजन क्रियापेक्षया बोध्यते एवं भोजन क्रियायां पान क्रियापेक्षया बोध्यते एवं पान क्रियायां तु व्रजन क्रियापेक्षया पौर्वकाल्यं बोध्यते। किंतु व्याकरण शास्त्रे तिङन्त बोध्य क्रियायाः एव प्राधान्येन तत्र अन्यासां क्रियायाम् अव्यवहितोत्तरत्वादि संबंधेन विशेष्य विशेषण भावः न स्वीकर्तुं शक्यते। तो अनुभवस्तु अयं वर्तते। एवं अनुभवम् आश्रित्य त्वा प्रत्यये बहुधा विचारः कृतः वर्तते।
महाकवीनां तथा अनेके प्रयोगाः सन्ति। यथा शिशिरकालमपास्य गुणोस्य नः कइह शीतहरस्य कुचोष्मणः। अत्र केवल व्याकरण शास्त्र दृष्ट्या यदि विचारयामः तदा क्त्वा प्रत्ययस्य अत्र अनुपपत्तिः भवति। यतो हि अस्य कुचोष्मणः कः गुणः अस्ति इति अस्ति भवति क्रिया यत्र गम्यमाना वर्तते, तस्याः क्रियायाः कर्ता यत्र वर्तते गुणः, और शिशिर कालम अपास्य यत्र अपासन क्रियायाः कर्ता वर्तते कुचोष्मा। तर्हि भिन्न कर्तृकत्वात् अत्र प्रयोगः साधुः नास्ति इति व्याकरण दृष्ट्या वक्तुं शक्यते। किन्तु यतो हि तत्र तिङन्त क्रियापेक्षया पूर्वकालता त्वा प्रत्ययेन बोध्यते। किन्तु व्यक्ति विवेककारः विचारितवान् यत् अत्र शीतहरस्य इत्यत्र शीतहरण क्रिया वर्तते, तो शीतहर शब्देन सुबंत शब्देन शीतहरण क्रियायपि बोध्यते। तदुत्तर गतेन अच प्रत्ययेन अत्र कर्ता अपि बोध्यते। अत्र कर्तरी या गुणीभूता शीतहरण क्रिया वर्तते, तदपेक्षम एव पूर्वकालता अपासन क्रियायां वर्तते इति यदा विचार्यते कुचोष्मा एव शिशिरकालम अपास्यति स एव च शीतं हरति इति यदा प्रयोगः क्रियते तदा तिङन्तेन यदि प्रयोगः क्रियते कुचोष्मा शिशिरकालम अपास्य शीतं हरति, तदा तो व्याकरण शास्त्र दृष्ट्या तत्र भिन्न कर्तृकत्वं न प्रतीयते। किंतु शीतहरस्य इत्यत्र कृदन्तेन या क्रिया शीतहरण क्रिया उक्ता सा कर्तरी गुणीभूता वर्तते। अतः भिन्न कर्तृकत्वस्य यत्र भ्रमः वर्तते, वस्तुतः भिन्न कर्तृकत्वं नास्ति। ऐसा राजाज्ञा नास्ति यत् तिङन्त बोध्य क्रियापेक्षया एव पूर्वकाल्यं ग्राह्यम्। एतादृशाः विचाराः एवं समर्थं तत्र समर्थ सूत्रमाश्रित्य व्यक्ति विवेके विचाराः बहुधा कृताः सन्ति। एतादृशाः ये व्याकरण शास्त्रीय संबद्धाः विषयाः सन्ति, तान् आश्रित्य व्याकरण शास्त्रीयाः विद्यार्थिनः शोधं कर्तुं शक्नुवन्ति, येन तत्र विचारयितुं शक्यते यत् व्यक्ति विवेककारस्य एतत् प्रतिपादनं सम्यक् अस्ति अथवा नास्ति। एवं उपमादीनाम् अलङ्काराणाम् अनेके भेदाः यत्र प्रतिपाद्यन्ते, तत्र अनेके व्याकरण शास्त्रीयाः विषयाः सन्ति। एवं अलंकार शास्त्रे शाब्दबोधस्य प्रक्रिया यत्र वर्तते, यथा रसगंगाधरे उपमालंकार प्रकरणे व्याकरण शास्त्र दृष्ट्या एवं च न्याय दृष्ट्या शाब्दबोधः सादृश्यस्य मीमांसा दृष्ट्या न्यायादि दृष्ट्या च विचारः बहुधा कृतः वर्तते।
शाब्दबोधे क्रियायाः एव प्राधान्यं भवति इति दण्डिना अलंकार शास्त्रे प्रोक्तं वर्तते यत् कर्ता यद्युपमानं स्यात् न्यग्भूतोऽसौ क्रियापदे स्वक्रिया साधन व्यग्रह नान्य मन्यद अपेक्षितुम इत्यादि वर्तते तत्र। एवं शाब्द बोध संबंधिनी अनेका तत्र मतिः अस्ति, अनेके विचाराः सन्ति। इत्थं शब्द शक्ति विषये प्रवृत्ति निमित्त विषये चतुष्टयी शब्दानां प्रवृत्तिः ध्वनि शास्त्रे प्रकृति प्रत्ययादीनां यत्र व्यंजकता वर्तते एवं स्फोटवादः यत्र उल्लिखितः वर्तते ध्वनि स्थापन प्रसंगे यथा लोचने व्याकरण शास्त्र सम्मतः ध्वनि शब्दस्य यह त्रिधा अर्थः प्रदर्शितः अभिनव गुप्तेन त्रिधा अर्थः प्रदर्शितः। इत्थं व्याकरण अलंकार शास्त्रे काव्य शास्त्रे व्याकरण शास्त्रीय विषयानामपि यत्र तत्र परिष्कारः वर्तते, स्फोटवादः यः वर्तते तमेव आश्रित्य ध्वनि प्रस्थानं प्रवर्तितम् अस्ति। वक्रोक्ति संप्रदायः तत्रापि पदपूर्वार्ध वक्रता वर्तते, पदपरार्ध वक्रता वर्तते। एवं अलंकार शास्त्रस्य श्रृंगार प्रकाश नामा ग्रंथः अनुसंधान दृष्ट्या इदानीं यावत् विचारितः नास्ति। तत्र 12 शब्दाः, 12 अर्थाः, 12 तत्र साहित्य पदवाच्याः संबंधाः विचारिताः। यत्र व्याकरणादि शास्त्र दृष्ट्या 8 संबंधाः विचारिताः सन्ति। शेषाः 4 संबंधाः विशुद्ध काव्यशास्त्रीयाः सन्ति। अतः तत्रापि व्याकरण शास्त्रस्य अनेका सामग्री लभ्यते। एवं अखंड वाक्यार्थवादः यः वर्तते सोऽपि अनेकधा चर्चितः वर्तते श्रृंगार प्रकाशे अभिधावृत्त मात्रिकायाम्। एवं काव्यशास्त्रे शास्त्रांतरीय विषयानुसंधान संभावनायाः सन्ति। तत्र व्याकरण शास्त्रीयाः संभावनास्तु नाना तत्र भवितुम् अर्हति। अतः तत्रत्यं कंचन विषयं स्वीकृत्य शोधः विधातुं शक्यते। तदनन्तरं दर्शन विषयानुसंधान संभावनाः अनेकाः सन्ति। दर्शनं विना तु किमपि शास्त्रं न भवति। अतः अलंकार शास्त्रस्य विकासे दर्शन शास्त्रस्य महदवदानं वर्तते। तो वेदांत तत्वम् अलंकार शास्त्रे कुत्र कुत्र वर्तते, पूर्व पक्ष रूपेण कुत्र आगतम्, उत्तर पक्षेन कुत्र आगतम्। यथा रसगंगाधरः वर्तते तत्र यदि नव्यमतस्य रसस्वरूपस्य तत्वं
जिज्ञासते एवं च अभिनव गुप्त सम्मत रस पदार्थः यदा विचार्यते तदा वेदान्तस्य महान् उपयोगः कृतः वर्तते। यथा साक्षी भाष्यः रसः तर्हि साक्षी पदार्थः कः, वेदान्तस्य प्रत्यक्ष प्रक्रिया क्या यथा उच्यते तत्त्वं वाक्यज बुद्धिवत् तत्त्वमसि इति वाक्यस्य प्रयोगः भवति, तेन जन्यः बोधः यः वर्तते तत्र तस्मिन् बोधे प्रत्यक्षतापि एवं च शब्दजन्यतापि परोक्षतापि कथं वर्तते इत्यादयः विचाराः तत्र सन्ति। एवं मीमांसायास्तु अनेकधा तत्र साहाय्यं काव्यशास्त्रे गृहीतं वर्तते। अभिहितान्वयवादः वर्तते, अन्विताभिधानवादः वर्तते, तयोः समुच्चयः वर्तते, अखंड वाक्यार्थवादे द्वयोः अपि वादयोः अभावः विचारितः वर्तते। तत्र कश्चिदपि पुरुषः यदा कांचित भाषां शास्त्र माध्यमेन कोशादि माध्यमेन व्याकरण माध्यमेन ज्ञातुं प्रवर्तते तदा पूर्वं पदं जानाति, तदनन्तरं पदार्थं जानाति, तदनन्तरं वाक्यार्थं जानाति। तो एषा शाब्दी यात्रा कदाचित् पदात् प्रारभते, तदाश्रित्य अभिहितान्वयवादस्यापि प्रयोगः उपयोगः अस्ति। किंतु या भाषा व्यावहारिकी भवति तत्र वाक्यानि प्रयुज्यन्ते, अतः वाक्यात् प्रारभ्यमाना शाब्दी यात्रा पदे विश्राम्यति, अतः अन्विताभिधानवादः अपि वर्तते। अतः तयोः समुच्चयः स्वीकरणीयः। यदा अखंड वाक्यार्थवादः स्वीकरणीयः तदा वैयाकरण मतम् अनुसन्धेयम्। एवं कश्मीर प्रसिद्धाः ये काव्यशास्त्रकाराः तेषां ये काव्यशास्त्र ग्रन्थाः सन्ति तत्र प्राधान्येन शैवागमस्य तत्रत्यस्य शैवागमस्य प्रभावः संलक्ष्यते। मम्मटेन नियतिपदं प्रयुक्तम्। कश्मीर प्रसिद्धालंकार शास्त्र ग्रंथाः ये सन्ति तेषां ज्ञानाय शैवागम सिद्धान्तस्य ज्ञानम् अपेक्षितं भवति। तदाधारेणैव मुख्य रूपेण व्यंजनायाः स्थापना विधातुं शक्यते। तन्मते शब्दः कः वर्तते, अर्थः कः वर्तते। शब्दः केवलं न्यायशास्त्र दृष्ट्या यदि विचार्यते कि श्रुतिग्राह्यः शब्दः भवति, परापश्यन्त्यादि रूपः विचारः यदि न क्रियते तर्हि अनेकधा विसंगतयः भवन्ति। एवं महिमभट्टेन काव्यानुमितिः साधिता, श्रीशंकुकेन रसस्य अनुमितिः उक्ता। तत्र अनुमानस्य प्रयोगः भवति। न्यायशास्त्रं तत्र आश्रितं वर्तते। एवं बौद्ध
दर्शनम आश्रितम वर्तते अपोहवादे कि अपोहोपि पदार्थ भवति एवं क्षणभंगवादः वर्तते कि प्रतिक्षणं भिद्यमानेषु नित्याद्यर्थेषु इत्यादि यत्र उच्यते। इत्थम् एकः शोधप्रबन्धः भवितुम् अर्हति। तद्दर्शनशास्त्रस्य यः विद्यार्थी वर्तते स काव्यशास्त्रम् आश्रित्य काव्यशास्त्रे प्रयुक्तानां दार्शनिक तत्त्वानाम् अनुसन्धानम् अथवा एकम् एव दर्शनं स्वीकृत्य अनुसन्धानं कर्तुं तत्र शक्यते। मनमत्या मुख्यौ द्वौ विषयौ स्तः। तत्र व्याकरण छात्राणां दर्शन छात्राणां च तत्र अवसरः अनुसन्धातुं लब्धुं शक्यते। एवं अग्रे यदि सरामः तर्हि काव्यशास्त्रीय विषयानुसंधान संभावना ये साहित्य शास्त्रस्य छात्राः सन्ति तेपि किमपि नवीनम् अप्रसिद्धम् अनुसन्धातुं शक्नुवन्ति। तत्र केचन बिन्दवः अत्र प्रदर्श्यन्ते। भारतीयालंकार शास्त्रीय विषयानुसंधानस्य संभावना कुत्र अस्ति? यत्र विचारास्तु पूर्वं जाताः अनुसंधानानि जातानि किन्तु तत्रापि किंचित विचारयितुं शक्यते। नाट्यशास्त्रे 37 नाट्य लक्षणानि स्वीकृतानि सन्ति। एवं 33 नाट्यालंकाराः सन्ति। येषां लक्षणानां 37 नाट्यलक्षणानां 33 नाट्यालंकाराणां च काव्यशास्त्रीयालंकाराणां विकासे अवदानं वर्तते। एते स्रोतांसि भवन्ति अलंकाराः, नाट्यालंकाराः, नाट्यलक्षणानि। अतः एतद् विषयद्वयमपि स्वीकृत्य अनुसन्धानं कर्तुं शक्यते। एवमेव नाट्यस्य 5 सन्धयः सन्ति। तेषां सन्धीनां 64 अंगानि सन्ति। तानि आश्रित्य अनुसन्धानं कर्तुं शक्यते। तत्र साहित्य दर्पणादौ तु उदाहरणानि प्रदत्तानि सन्ति, किन्तु तानि आश्रित्य अन्यानि यानि नाटकानि सन्ति तेषाम् अनुसन्धानं न भवति। अन्यानि यानि नाटकानि सन्ति तत्र प्रायेण अनुसन्धानं भवति। यत्र रसः कः वर्तते, एवं वर्तते, गुणः कः अस्ति, अलङ्कारः अस्ति, एतावदेव प्रायेण भवति। किन्तु तत्र सन्धिदृष्ट्या एवं च सन्ध्यङ्गदृष्ट्या
अपि अनुसंधानं विधातुं शक्यते। काव्यशास्त्रे अलंकारध्वनिः यः वर्तते तम आश्रित्य अपि नूतनम् अनुसंधानं कर्तुं शक्यते। लक्ष्य ग्रंथेषु केचन अलंकाराः ध्वनि रूपेण प्रदर्शिताः सन्ति। तत्र विचारणीयं भवति किं सर्वे अलंकाराः ये सन्ति आनन्दवर्धनेन तु उक्तं यावन्तः अलंकाराः सन्ति ते प्रायेण ध्वनि रूपाः अपि भवितुम् अर्हन्ति, किन्तु समेषाम् अलंकाराणां ध्वनि रूपता कथं संभवति, कुत्र उदाहरणम् अन्वेष्टुं शक्यते, तो प्रयत्नस्तु अपेक्षितः वर्तते। इदानीं तु प्रायेण स एव विषयः गृह्यते यत्र अनेकाः सामग्र्यः लभ्यन्ते, पूर्वमेव अनुसन्धानानि विहितानि सन्ति, अतः कश्चन परिश्रमः कर्तुं न शक्यते। अतः नूतनं किमपि विषयं स्वीकर्तुं कश्चन विरलः एव प्रयतते, तो अलंकारध्वनिः वर्तते। एवं गुणान् आश्रित्य गुणविषया या वर्तते अवधारणा सा प्रायेण तथा स्फुटा नास्ति। अतः गुणान् आश्रित्य अपि अनुसंधानं विधातुं शक्यते। 10 गुणाः सन्ति, 20 गुणाः सन्ति, 3 गुणाः सन्ति। गुणाः रसमात्रधर्माणः, रसमात्रे एव ते तिष्ठन्ति, रसमात्र गताः सन्ति, अथवा गुणाः शब्दार्थगताः अपि साक्षात् सन्ति। यथा मम्मटादयः वदन्ति रसमात्र वृत्तयः भवन्ति गुणाः, किन्तु पंडितराज जगन्नाथ वदति द्रुत्यादि चित्तवृत्ति प्रयोजकत्वं वर्तते गुणः, स शब्दगतः, अर्थगतः, वर्णरचनागतः, रसगतः अपि सामान्येन वर्तते। तो गुण विषयम् अपि आश्रित्य विधातुं शक्यते। एवं अलंकार शास्त्रे 6 प्रस्थानानि प्रवृत्तानि सन्ति। तत्र एकम् अनुमिति प्रस्थानम् इति वक्तुं शक्यते। काव्यानुमितिः इति महिमभट्टेन साधिता। श्री शंकुकेन एषा काव्यानुमितिः प्रादुर्भाविता इति वक्तुं शक्यते। तर्हि अनुमितिम् आश्रित्य अपि एकं शोधप्रबन्धं निर्मातुं शक्यते। श्रृंगारप्रकाशे 4 साहित्यानि यानि सन्ति, तत्र दोषहानं, गुणोपादानम्, अलंकारयोगः, रसाभियोगः इत्यादि एते 4 तत्र संबंधाः साहित्यपदवाच्याः सन्ति। तत्र कश्चन विचारः काव्यशास्त्रीय ग्रंथतः पृथक् लभ्यते। यथा तत्र शब्दगत गुणाः सन्ति, अर्थगताः सन्ति, उभयगताः, सर्वे 24 गुणाः भवन्ति। अलंकाराः ये सन्ति ते अलंकाराः अपि शब्दगताः, अर्थगताः एवं उभयालंकाराः सन्ति। तत्र नवीनता किं काचन लभ्यते।
तत्र विचारः वस्तुतः न जातः, तथा विचारः न जातः। एवं यह भोजराजस्य रसविषयकः विचारः वर्तते, रसावियोग रूपं साहित्यं यत् विचारितं तत्र रसः पृथक् एव स्वीकृतः। तत्र श्रृंगार प्रकाश इति नाम्ना वयं प्रायेण जानीमः यत् श्रृंगार रसः तत्र यः रतिरूपः वर्तते स एव अस्ति। किन्तु श्रृंगार शब्दस्य तत्र व्यापकः अर्थः वर्तते। श्रृंगारः आत्मनः अभिमानः वर्तते, अहंकारः वर्तते। अहंकारादेव रत्यादयः भावाः प्रस्फुटन्ति, तत्रैव विलयं जानति। अतः अहंकारः यः वर्तते स एव रसपदेन उक्तः। तत्र अनेकधा विचारकरणस्य अवसरः अस्ति। तो यदि कश्चन नवीनम् अनुसन्धातुं शक्नोति तदा तथा कर्तुं श्रृंगार प्रकाशस्य एकैकम् अपि प्रकाशं गृहीत्वा एकैकः शोध प्रबन्धः निर्मातुं शक्यते। एवं एकः अयमपि विषयः भवितुम् अर्हति, यावन्तः अलंकार ग्रन्थाः सन्ति तत्र अलंकार ग्रन्थानां यावन्ति मंगलपद्यानि सन्ति तेषां मंगलपद्यानाम् एकत्र संकलनं कर्तव्यम्। तेषां च व्याख्यानं साहित्यशास्त्रदृष्ट्या व्याकरणशास्त्रदृष्ट्या एवं च कर्तुं शक्यते। अतः मंगलपद्यानि एव आश्रित्य एकः शोधप्रबन्धः निर्मातुं शक्यते। एवं नाना टीका ग्रन्थाः ये सन्ति तत्रापि मंगलपद्यानि सन्ति। अतः तानि अपि आश्रित्य अनुसंधानं विधातुं शक्यते। तो भारतीयालंकार शास्त्रीय विषयानुसंधानस्य काश्चन जाः संभावनाः मद्बुद्धौ स्फुरिताः ताः अत्र प्रतिपादिताः। पुनश्च इदानीन्तनाः अनेके अलंकार ग्रन्थाः अपि रच्यन्ते इदानीन्तनैः मनीषिभिः। तत्र पाश्चात्यालंकार शास्त्रस्य वर्तते प्रभावः। अतः पाश्चात्यालंकार शास्त्रीय विषयानाम् अनुसंधानस्यापि संभावना अस्ति। यथा मानवीकरणम् इत्यपि अलंकारं मन्वते, यद्यपि तस्य अंतर्भावः कुत्र अत्र कर्तुं शक्यते इति विचारणीयम्। छाया पदार्थः विचारितः वर्तते, बिंबं विचारितं वर्तते। तत्र बिंबानि अनेकानि भवन्ति, इंद्रियाधारेण अनेकानि भवन्ति। चाक्षुषं बिंबं कि कविः वर्णयति तो चाक्षुषं बिंबं कीदृशम् अंतःकरणे निर्मीयते। तो बिंबम् आश्रित्य एवं अनुकरण सिद्धान्तः यः वर्तते अरस्तु महोदयस्य, तस्यापि आधुनिक ग्रंथेषु चर्चा कृता वर्तते। अतः पाश्चात्यालंकार शास्त्रीय विषयाः ये संस्कृते स्वीकृताः सन्ति तानपि समाश्रित्य अनेके ग्रन्थाः स्वीकर्तुं शक्यन्ते। पुनः केचन
अनति प्रसिद्धाः सन्ति अलंकार ग्रंथाः, ये अति प्रसिद्धाः न जाताः, तानपि आश्रित्य अनुसंधानं विधातुं शक्यते। अनति प्रसिद्धालंकार ग्रंथ विषयानुसंधान संभावना। अलंकार ग्रंथानाम एका सूची प्रामाणिक रूपेण प्रस्तुता वर्तते। श्रीमता स्वनामधन्येन राधावल्लभ त्रिपाठी महाभागेन यस्य ग्रंथस्य नाम वर्तते ये बिबिलियोग्राफी ऑफ अलंकार शास्त्र। अत्र अनेकेषाम् अलंकार ग्रंथानां संस्कृते वर्तमानानां परिचयः प्रत्यह वर्तते। कः अलंकार ग्रंथः, कस्मिन् काले कस्मात् स्थानात् च प्रकाशम् आनीतः इति विवरणं वर्तते। एतत् पुस्तकं प्रतिभा प्रकाशनतः प्रकाशम् आनीतं वर्तते। तत् पुस्तकं द्रष्टव्यं, यत्र एक नामानः ग्रंथाः बहवः सन्ति, तेषां तुलनात्मकम् अध्ययनं कर्तुं शक्यते। स्वतंत्र ग्रंथाः अपि केचन सन्ति। ते केषाञ्चित् नामानि यत्र उच्यन्ते। अकबर शाही श्रृंगार दर्पणः पद्म सुंदरस्य अस्ति। अलंकार कौस्तुभः कर्णपूरस्य एकः वर्तते। अपरम् अलंकार कौस्तुभं वर्तते विश्वेश्वर पाण्डेयस्य, यः सुकुमारमतीनां कृते कठिनः अस्ति, किन्तु तस्य अनुसंधानं यथा अपेक्षितम् अस्ति तथा अनुसंधानम् इदानीं यावत् न विहितं, यतो हि तत्र कश्चित् प्रौढमतिः अनुसंधाता प्रायेण न प्रवर्तते। द्वित्राणि अनुसंधानानि तदाश्रित्य विहितानि सन्ति। एवं कर्णपूरस्य अलंकार कौस्तुभः विश्वेश्वर पाण्डेयस्य च। एवं नवीनेष्वपि सन्ति। अभिनवरसमीमांसा वर्तते ब्रह्मानंद शर्मणः। अलंकार दर्पणः अस्ति विश्वनाथस्य। अलंकार प्रदीपः विश्वेश्वर पंडितस्य। अलंकार मंजरी तिरुमल भट्टस्य। अलंकार मंजरी बेनी दत्तस्य। अलंकार महोदधिः नरेंद्र प्रभ सूर्य वर्तते। अलंकार मुक्तावली वर्तते। एवं एकावली विद्याधरस्य वर्तते। एवं अलंकार संजीवनी अस्ति। कवि कंठाभरणं क्षेमेन्द्रस्य वर्तते। काव्य परीक्षा श्री वत्सलांछनाचार्यस्य वर्तते। काव्यालोकः अस्ति। एवं एका सूची मया यत्र तत्साहाय्येन निर्मिता अस्ति। अतः तान् ग्रंथान् अपि आश्रित्य एवं कर्तुं शक्यते। काव्य परीक्षा श्री वत्सलांछनाचार्यस्य, काव्यालोकः हरिप्रसादस्य, काव्य सत्यालोकः ब्रह्मानंद शर्मणः, काव्यहाकिनी काव्यानुशासनं वाग्भटस्य, काव्यानुशासनं हेमचंद्रस्य। एवं द्वयोः काव्यानुशासनयोः तुलनात्मक दृष्ट्या अनुसंधानं विधातुं शक्यते। काव्यालंकार कारिका रेवा प्रसाद द्विवेदीनाम्। एवं काव्यालोकः काव्यालंकार चंद्रिका, चमत्कार चंद्रिका, रस चंद्रिका, रसमंजरी भानुदत्तस्य। एतस्य उपरि तु जातम् एव मन्ये। तो अनेके यत्र ग्रंथाः नामग्राहं गृहीताः सन्ति। तत्र
भक्ति रसामृत सिंधुस्तु अस्त्येव साहित्य सुधा सिंधु एवं अनेके ग्रंथाः तत्र सन्ति। साहित्य शारीरिकम् अपि वर्तते रेवा प्रसाद द्विवेदी महाभागानां यत्र नूतन दृष्ट्या विचारः कृतः अभिनव काव्यालंकार सूत्राणि राधा वल्लभ त्रिपाठिनां वर्तते यत्र लोकानुकीर्तनं काव्यम् इत्यादि तत्र पाश्चात्य काव्यशास्त्रस्यापि प्रभावः अस्ति। अभिराज यशोभूषणम् अभिराज राजेंद्र मिश्र महाभागानाम् अस्ति यत्र काव्यस्य विभागः पृथक् रूपेण कृतः वर्तते कि किंचित् काव्यं सहृदयास्वाद्यं भवति किंचित् काव्यं साधारणजनास्वाद्यं भवति किंचित् विद्वदास्वाद्यं भवति एवं विचाराः तु अलंकार शास्त्रे नैके प्रवर्तमानाः सन्ति। अतः सूची मया अत्र निर्मिता अस्ति पीपीटी माध्यमेन अत्र अस्ति तत्र अनुसंधानं विधातुं शक्यते। पुनः काव्यशास्त्रस्य टीका ग्रंथाः ये सन्ति तेषु टीका ग्रंथेषु अपि बहुषु तथा अनुसंधानं न जातः। एवं यथा ध्वन्यालोकः यः वर्तते तस्य लोचनं वर्तते दीधितिः वर्तते एवं तत्र तारामती इत्यादयः टीकाः सन्ति। ताः टीकाः आश्रित्य तुलनात्मकम् अनुसंधानं विधातुं शक्यते। व्यक्ति विवेकस्य अनेकाः टीकाः सन्ति तत्र अकाल जलदस्यापि श्रूयते किंतु मन्ये प्रकाशं सा टीका न आनीता तत्र पाण्डुलिपि रूपेण मन्ये क्वचित् अस्ति। एवं रूय्यकस्य व्याख्यानं वर्तते मधुसूदन शास्त्रिणः व्याख्यानं वर्तते रेवा प्रसाद द्विवेदिनः टीका वर्तते। व्यक्ति विवेकस्य रूय्यक टीकायाः एव केवलम् एकम् अनुसंधानं कर्तुं शक्यते। व्यक्ति विवेकस्य रूय्यक टीकायाः रूय्यक कृत व्याख्यानस्य समीक्षात्मकम् अध्ययनम् इति एकः शोध प्रबन्धः भवति यत्र नूतनाः विषयाः आयान्ति व्यञ्जनायाः कथं रूय्यकेन स्थापना क्रियते। तो रूय्यकस्य अयं ग्रन्थः यदा न दृश्यते तदा न विचारः तथा व्यञ्जना विषये कर्तुं शक्यते। महिम भट्टेन ये दोषाः ध्वनिलक्षणे प्रदर्शिताः तेषां सम्यक् उत्तरम् अस्यां टीकायां दत्तम् अस्ति। अभिनव भारती या वर्तते तत्र काव्यशास्त्रम् आश्रित्य रस विषया भाव विषया जा अभिनव भारती तामपि आश्रित्य अनुसंधानं विधातुं शक्यते। काव्य प्रकाशस्य तु नानाः टीकाः सन्ति तत्र संकेत नामा एव संकेत नामकं टीकाद्वयं वर्तते। एकः संकेत नामा टीका ग्रंथः वर्तते माणिक्यचंद्रस्य अपरः वर्तते रूय्यकस्य। अतः द्वयोः संकेतयोः तुलनात्मकम् अध्ययनं विधातुं शक्यते। एवं काव्यादर्श विवेक दीपिका दर्पण साहित्य चूड़ामणि संप्रदाय प्रकाशिनी मधुमती विस्तारिका सारबोधिनी काव्य प्रदीप इत्यत्र तु जातं काव्य प्रकाश खंडन आदर्श सुधा सागर एवं प्रभृतयः टीकाः सन्ति। तत्र गोकुलनाथ महोदयानां विवरण टीका या वर्तते सा तु
अपूर्वम एव तत्त्वं काव्य प्रकाशस्य उद्घाटयति। एवं काव्य प्रकाशस्यैव टीकाः नाना सन्ति। तो यत्र प्रायेण तत्र पुनः अनुसंधानं विधातुं शक्यते, टीकाया रहस्यं तत्र निःसारयितुं शक्यते। साहित्य दर्पणस्य रुचिरा लक्ष्मी प्रभृतयः टीकाः सन्ति। अलंकार सर्वस्व संजीवनी वर्तते, अलंकार सर्वस्वस्य टीका अस्ति। एवं रसगंगाधरस्य नाना टीकाः सन्ति। मर्म प्रकाशः, सरला, चंद्रिका, रसचंद्रिका, सुबोधिनी, एतासां टीकानाम् अपि तुलनात्मकं समीक्षणात्मकम् अध्ययनं विधातुं शक्यते। यद्यपि एकैकां टीकाम् आश्रित्य अनुसंधानानि विहितानि, तथापि तानि समाश्रित्य एवं कर्तुं शक्यते। एवं टीका ग्रंथानां मंगलपद्यानि यतेव बहूनि हृद्यानि सन्ति। तत्र 16 टीकाभिः सह प्रकाशितः यः नागप्रकाशनतः वर्तते काव्य प्रकाशः, तत्रैव कांचन टीकाम् आश्रित्य अनुसंधानं विधातुं शक्यते। एवं टीका ग्रंथेषु अपि काव्यशास्त्र भिन्नानि तत्त्वानि उपलभ्यन्ते। अतः तेषामपि अनुसंधानं तत्र कर्तुं शक्यते। एवं आंग्ल टीकाः अपि, आंग्ल भाषायाः अपि टीकाः विचाराः ये कृताः सन्ति, तेषामपि अध्ययनं विधाय तत्र संस्कृते कश्चन विचारः कर्तुं शक्यते। भाषान्तरे अलंकार शास्त्रस्य सिद्धान्तः यः वर्तते सः सम्यक् प्रतिपादितः अथवा न प्रतिपादितः इति विचारः तत्र कर्तुं शक्यते। तत्र एकः पुनः विचारः उदेति, अनुसंधान प्रसिद्धानुसंधान ग्रंथ विषयानुसंधान संभावनाः भवितुम् अर्हन्ति। संस्कृते अनेके अनुसंधान ग्रंथाः प्रणीताः सन्ति, ये पुरातनाः जाताः। तत्र किं विचारितं किं कृतम्, अतः द्वित्रान् ग्रंथान् आदाय तत्र तथा विचारः कर्तुं शक्यते। हिंदी निष्ठाः एवं अनुसंधान ग्रंथाः बहवः सन्ति। आंग्ल निष्ठा अनुसंधान ग्रंथाः सन्ति, आंग्ल भाषायाम् अपि सन्ति। एवं काव्यशास्त्रम् आश्रित्य तत्र यदि विचारः विधीयते तर्हि अनुसंधानस्य अनेकाः संभावनाः भवितुम् अर्हन्ति। एवं मया यत् अत्र विचारितं तत्र किं ग्राह्यं वर्तते किम अग्राह्यं वर्तते इत्यत्र निरक्षीर विवेकिनः भवन्तः एव प्रमाणानि सन्ति। अद्य भवद्भिः एवं श्रीमद्भिः कुलपति महोदयैः स्वनामधन्यैः शशिनाथ झा महाभागैः अवसरः मह्यं कल्पितः, अतः तान् प्रणमामि, सर्वान् प्रणमामि, सर्वेभ्यो धन्यवादः इत्यभिधाय विरमामि। प्रणामाः। आचार्यैः विस्तरेण अत्र विचाराः समुपस्थापिताः। यथा च आचार्येण प्रत्यपादि यदि केचन विचाराः भवद्भिः ग्राह्याः अग्राह्या वा इति भवन्तः अत्र विचारयन्तु, किन्तु अस्मिन् प्रसंगे अहम् अत्र विवक्ष्यामि। यावन्ताः विचाराः भवद्भिः अत्र उपस्थापिताः, अमी सर्वेपि विचाराः अस्माभिः शोधछात्रैश्च
अवश्यं ग्राह्याः सन्ति इत्यत्र नास्ति शंका प्रति। किंच यदि कस्यचित् अत्र संशीतिः अस्ति, कश्चित् किमपि जिज्ञासते, तर्हि असौ छात्रः स्वीयं हस्तम् उत्थापयेत्, तस्मै अहम् अनुमतिं दास्यामि, सः अत्र आचार्यान् प्रष्टुं पारयति, यदि कश्चित् अस्ति तथा। मन्ये सर्वेपि छिन्न संशयाः सन्ति। आचार्यैः वैयाकरणानां कृते अपि आदौ या विषयः उपस्थापितः, स विषयः न केवलं शोधार्थीनां कृते उपयोगी अस्ति, अपि तु ये अध्यापकाः सन्ति, ये खलु अध्यापनकर्मणि रताः सन्ति, तेषां कृते अपि अयं विषयः नितान्तम् उपयोगी अस्ति। अतः तैः अध्यापकवृन्दैरपि अत्र अवधेयमस्ति। आचार्याः, मम अत्र संशयः अस्ति, भवद्भिः अत्र यथा एका विषयः उपस्थापितः आदौ, स्नात्वा पीत्वा भुक्त्वा व्रजति इत्यत्र आख्यातार्थ क्रिया निरूपितम् अप्राधान्यं स्नानक्रियायां, भोजनक्रियायां एवं च पानक्रियायाम् अस्ति। तो समानकर्तृकयोः पूर्वकाले इत्यनेन सूत्रेण तत्र आख्यातार्थ क्रिया निरूपितं यत् पूर्वत्वम् अस्ति तत्रैव अक्त्वा प्रत्ययः प्राप्नोति। ततः प्राक् या क्रिया अस्ति, नाम स्नानक्रिया अथवा पानक्रिया, तस्मिन् आख्यातार्थ क्रिया निरूपितं पूर्वत्वं नास्ति। तस्मात् कथं तत्र अक्त्वा प्रत्यय इत्येव अभिप्रायः वा अथवा अन्यथा गृहीता मया? वस्तुतः व्यक्ति विवेककारस्य स्वकीयः विचारः अस्ति कि यत् पूर्वकालतः यदि गृह्यते तर्हि अनुभव विरोधः भवति। एवं विधास्यते कि रामः स्नात्वा व्रजति, पुनः भविष्यति रामः भुक्त्वा व्रजति, पुनः रामः पीत्वा व्रजति। तत्र लोकानाम् अनुभवः तत्र भवति अस्मात् वाक्यात् कि रामः पूर्वं स्नातवान्, ततः भुक्तवान्, ततः पीतवान्, ततः गतवान्। अतः अनुभवम् आश्रित्य विचारः कर्तव्यः, लक्ष्यम् आश्रित्य लक्षणस्य निर्माणं भवति। तत्र व्याकरणस्य प्रक्रिया वर्तते यत् सर्वेषाम् आख्यात क्रियायाम् एव अन्वयः भवति। अरुणाधिकरण न्यायेन तत्रैव अन्वयः। तो मध्ये याः क्रियाः सन्ति तयोः मध्ये गुणप्रधान भावेन अन्वयः भवितुं न अर्हति। एवं शब्दबोधः न भवितुम् अर्हति यत् स्नानोत्तर, भोजनोत्तर, पानोत्तर गमनम् एवं न भवति। तत् अत्र तु व्याकरणस्य समस्या वर्तते, व्याकरण शास्त्रं वर्तते, किन्तु अनुभवः स्थलेषु नाम क्वचित् सामानाधिकरण्येन, क्वचित् च जन्यत्वसम्बन्धेन, क्वचित् च व्याप्यत्वसम्बन्धेन तत्र पूर्वकालक्रियायाः उत्तरक्रियायाम् अन्वयः क्रियते। अस्माकं भूषणसारे अत्र विचारः अयम् आगतः, तत्र समानकर्तृकयोः इति द्विवचनस्य सूत्रकारेण उक्तत्वात् कथं तत्र अनेकक्रिया विषये अक्त्वा प्रत्ययः भविष्यति, तदा तत्र पूर्व द्विवचनत्वम् अविवक्षितम् इति समाधानं दत्तमस्ति। एतदस्तु, किन्तु साधारणः जनः बोधते अस्मान्। सत्यं, नास्ति संशयः भवद्भिः यथा प्रतिपादितं। किञ्च महाकविनाम् अनेके प्रयोगाः सन्ति। यथा शिशिरकालम् अपास्य कुचोस्मनः कः गुणः स्यात्। तो कः गुणः, तो गुणः इति स्यात् वर्तते।
एवं तो स्यात् क्रियायाः कर्ता तु गुणः वर्तते सत्यम और कुचोष्मा एव शिशिरकालम् अपास्यति त्यजति। भिन्न कर्तृत्वम् अस्ति अत्र कथं त्वा प्रत्ययः? एवं एवं तर्हि महाकवीनाम् अनेके प्रयोगाः सन्ति, तेषाम् असाधुत्वम् अस्ति किम् इति अपाणनीयत्वम् अस्ति हाँ साधुत्वं न हाँ तो व्यक्ति विवेककारः विचारयति कि एवं लक्ष्यानुसारेण लक्षण निर्माणं कर्तव्यं, तेन विचारितं यत् नहीं कृदंत वाच्यापि जा क्रिया कृदंत बोध्या भी जा क्रिया वर्तते तदपेक्षया अपि पूर्वकाल्यं ग्राह्यम्। जी जी यदि उच्यते कुचोष्मा शीतकालम अपास्य शिशिरकालम अपास्य शीतम हरति, तो हरति इति यदा आख्यातेन क्रिया उपस्थाप्यते तदा तो व्याकरण शास्त्रेण विरोधः नास्ति, किंतु शीत हर इति कृदंत शब्देन उपस्थाप्यते, तत्र शीतहरण क्रिया कर्तरी गुणीभूता वर्तते, तस्मादेव कारणात् भिन्न कर्तृकत्वस्य भ्रमः वर्तते। तो शीतहरण क्रियायाः कर्ता कुचोष्मा एव अस्ति एवं अपाशन क्रियायाः अपि कर्ता स एव। तो एवं तथा तत्र विचारः कृतः, अतः तत्र व्याकरण शास्त्र दृष्ट्या विचारः करणीयः कि इदं समुचितम् अस्ति अथवा कः आधारः तस्य वर्तते। तो विचाराय एतत् अयं वर्तते कि महाकवीनाम् एतादृशाः प्रयोगाः असाधुत्वेन स्वीकरणीयाः अथवा अन्यत् उपायान्तरं मने आश्रयणीयम्। व्याकरणे आश्रितं तत्र कि अपास्य इति लेबन्त प्रतिरूपकम् अव्ययं वर्तते। सत्यं सत्यं किन्तु तथा लेबन्तेपि तावत् साध्यक्रियायाः प्रतीतिर्नास्ति, तत्रापि सिद्धाक्रिया एव। अस्तु तो एतादृशा विचाराः करणीयाः सन्ति। सर्वं शास्त्रं पृथक् पृथक् अस्ति न, माने मिलितं भूत्वापि कश्चन विशेषः तत्र भवति। अस्तु सम्यक् विचारः जातः भवता सह। वयम् उपकृताः भवन्तः। तर्हि अद्यतनी या कक्षा अस्ति, इयं कक्षा अत्रैव विरमति। आचार्याणां चरणकमलेषु मदीयाः साष्टाङ्गाः प्रणामाः। ते अत्र समागताः, अमूल्यं समयम् अस्मभ्यं दत्तवन्तः, अतः आचार्याणां कृते अत्र अस्मिन् कार्यक्रमे धन्यवादाः अस्माभिः प्रदीयन्ते। इयं कक्षा अत्रैव विरमति। सर्वेभ्यो नमः। प्रणामः आचार्य। प्रणामः सर्वेभ्यः। एवम् अस्तु।